నారాయణీయం దశకం 52 अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तथागमोक्षे ब्रह्मा परीक्षितुमनः स परोक्षभावं निन्येत वत्सकगणान् प्रवितत्य मायां वत्सानवीक्ष्य विवसे पशुपोत्करेतान् आनेतु काम इव धातृमतानुवर्ती त्वं स्वामि भुक्तकबलो गतवांस्तदानीं भुक्तांस्तिरोधिकसरोज भवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं सिक्यादिभाण्डमुरलीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव सिक्य गवलादिमयं दधानो भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरपि प्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिता च गावः एवं प्रतिक्षणविजृम्भितहर्षभारा निःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान्मकुटाङ्गदादि भूषान् चतुर्भुजयुजः सजलाम्बुदाबान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य दाता मायानिमग्नहृदयो विमुमोहयावत् एको बभूविद तथा कमलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नोतवति धातरि धामयाते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात् नारायण अखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणम्।